ज्ञाने वाराणस्यां विश्वेशं त्र्यम्बकं गौतमीतले हिमालये तु केदारं विश्लेषं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पिबेन् नरः सप्त जन्म कृतं पापं स्मरणेन विनश्यति यद अक्षर पद भ्रष्टं मात्राहीनं च यद् भवेत् तत् सर्वं क्षम्यतां देव प्रसीद परमेश्वरः यस्य स्मृत्या न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतं प्रमादात् कुर्वतां कर्म प्रच्यवेताधुरेषु यत् स्मरणादेव तत्सम्भो सम्पूर्णस्य श्रुतिः अपरा क्षमस्व परमेश्वरः आवाहनं न जानामि न जानामि कवार्चनं पूजां चैव न जानामि क्षम्यताम्।